राविर्हामिते ग्रीवाभ्यस्त उष्णिहाभ्यक्कीकसाभ्यो नूक्यात् यक्ष्मन्दोषण्यमगुंसाभ्याम् बाहुभ्याम् बिभ्रामिते आन्त्रेभ्यस्ते कुदाभ्यो वनिष्ठो रहृदयादधि यक्ष्मम् मदस्नाभ्याम् यज्ञः प्राशिभ्यो बिभ्रामिते ऊरुभ्याम् ज्येष्ठीमद्भ्याम् जङ्घाभ्याम् प्रमदाभ्याम् यक्ष्मद्विश्रोणीभ्याम् भासदाध्वगुंसो बिभ्रामिते मेहनाद्वलङ्करणाल्लोमभ्यस्ते नखेभ्यः यक्ष्मकम् सर्वस्मादात्मनस्तमिमम् बिभ्रामि ते अङ्गादङ्गाल्लोम्नो लोम्नो जातम् पर्वणि पर्वणि यक्ष्मकम् सर्वस्मादात्मनस्तमिमम् बिभ्रामि ते परादेहि शाबल्यम् ब्रह्मभ्यो विभजामसो तृत्यैषा पद्वती भूत्वा जाया विशते पतिम् अश्लीला धनोर्भवर्षति पापया मुया पदर्यद्वद्वैवाससास्वमङ्गमभिधित्सति क्रूरमेतत्कटुकमेतदपाष्ठवद्विषवन्नैतदत्कवे सूर्याय प्रत्यक्षम् विद्या